नक्षत्रं देवमिन्द्रियम् इदमासं विचक्षणौ अभिलासं जुहोतना यस्य भाञ्जिरस्मयो यस्य केतवः यस्येमा विश्वा भुवनानि सर्वाः सकृत्तिकाभिरभिसंवसानः अग्निर्नद्देव सुविदे दधातु वल्ली देवसेना समेत सुब्रह्मण्येश्वराय नमः शुद्धोदकस्नानं समर्पयामि श्री सुब्रह्मण्याष्टकम् ओं हे स्वामिनाथ करुणाकर दीनबन्धो श्री पार्वतीश मुखभङ्गज पद्मबन्धो श्री साई देवगण पूजित पाद पद्म वल्लीषणाद मम देहि करावलम्बम् देवादिदेवसुत देवगणाधिनाथ देवेन्द्रवन्द्य मृदुपङ्कज मञ्जुपाद देवर्षि नारद सुन्मुनीन्द्र सुगीत कीर्ते वल्लीषणाद मम देहि करावलम्बम् नित्यान्नदानन्दिताखिल रोगहारिन् तस्मात् प्रदान परिपूरित भक्तकाम नृत्यागम प्रणववाच्य निजस्वरूप वल्लीषणाद मम देहि करावलम्बम् क्रौञ्चा सुरेन्द्र परिखण्डन शक्तिशूला पाशादिशस्त्र परिमण्डित दिव्यपाणि श्रीकुण्डलेशधर तुण्डशिखीन्द्रवाह वल्लीषणाद मम देहि करावलम्बम् देवादिदेवरथमण्डल मध्यवेद्य देवेन्द्रपीठनगरं दृढचापहस्तम् शूरं निहत्य सुरकोटिभिरीड्यमान वल्लीषणाद मम देहि करावलम्बम् हीराजिरत्नमणियुक्तकिरीटहार केयूरकुण्डललसत्कवचाभिरामम् हे वीरतारकजयाभरवृन्दवन्द्या वल्लीषणाद मम देहि करावलम्बम् पञ्चाक्षरादिमनुमन्त्रितगाङ्गतोयैः पञ्चामृतैः प्रमुद्येन्द्रमुखैर्मुनीन्द्रैः पट्टाभिषिक्तहरयुक्तपरासनाथ वल्लीषणाद मम देहि करावलम्बम् श्रीकार्तिकेय करुणामृतपूर्णदृष्ट्या कामादिरोगकलुषीकृतदुष्टचित्तम् चिक्वातभावकलादरकान्तिकान्त्या वल्लीषणाद मम देहि करावलम्बम् सुब्रह्मण्याष्टकं पुण्यं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायान्ति सुब्रह्मण्यप्रसादतः सुब्रह्मण्याष्टकमिदं दातुरुत्थाय पठेदो कोटिजन्मकृतं पापं तक्षणादेव नश्यति మా అందరూ ఊరికి తగలండమ్మా నేను చేస్తాను ఎందుకు ఇబ్బంది పాలపాత్రం తగలండి చాలు చూస్తూ ఉండండి స్వామిని అనుకుంటూ ఉండండి చాలు ఎందుకంటే అందరూ వేస్తారు ఇబ్బంది ఓం ఆప్యాయస్వ సమేతుతే విశ్వతః సోమవృష్ణియం भवावाजस्य संगथे क्षीरेण स्नापयामि ओम सां शरवणभवाय नमः नमोस्तु सर्पेभ्यो एके च पृथिवी मनो ये अन्तरिक्षे दिवि तेभ्यः सर्पेभ्यो नमः कार्तिकेयाय